ओम सहना भवतु सहना भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतां तत्त्वा शेषानाः यदन्नेनातिरोहति एतावानस्य महिमा अतो जाया विश्वपुरुषः पादोऽस्य विश्वभूतानि पादास्यामृतं दिवि त्रिपादूत्वा उदयपुरुषः पादोऽस्याः भवात् पुनः ततो विश्वसक्रामां शासनेनाशने अभि तस्मात् विराडजायत विराजो आदिपुरुषः स जातो अत्यरिष्यत पञ्चाग्नि मदः पुरः यत्पुरुषेण अभिषाः देवा यज्ञमतन्वता वसन्तो आसिदाज्ञां ग्रीष्म इद्मः शरद्दविः सप्ताश्यान् हृदयः त्रिसप्ता समिदः कृतान् देवा यज्ञं तन्वनान् अपप्नान् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षान् पुरुषं जातमत्तः तेन देवा आयजन्ता साध्या शनिश्ये तस्माद्या सर्वतः सामानि जिज्जरे चन्दागुंसि जिज्जरे तस्माच्छात अशावयः यत्पुरुषं वैदिदुः तदेताम कल्पयामि कुङ्कीमास्य गावाहु गावूरो बाधा उच्यते ब्राह्मण्यस्य मुखमासीत् बाहुराजन्यकृतः गोरो तदेशे यद्देशे पद्मागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रस्याग्निश्च प्राणान् वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णुदो समर्तां पद्मां भूमिस्तोत्रां तदा लोकानं सकल्पया वेदाहमेकं पुरुषं महन्तम् आदित्यवर्णं तं वस्तुवारे सर्वाणि रूपाणि चित्य धीरा नामानि त्वां भूतां यदास्ते दाता पुरुस्त्यादिमुदायहारा शक्यः प्रविद्यान् वदतस्सस्रः तमेव विद्यानामत्ववते नान्यः वन्दा विद्याते अनाय प्रजापति सर्वि तद्वे अनन्तः आजायमानो बहुधा विजायते तस्य धीरा परिधानयन्ति योनिः मारीचना पदविच्युन्ते तथा ये देवेभ्यो तपतिः ये देवानां पुरोहितः पूर्वायो देवेभ्यो जातः नमो उत्साह ब्रह्मे इसे भक्तिजनतः देवा अग्रेभ्यो पुरान् अस्त्यैतुकां मुञ्ज्ञविद्या तस्यैव अशान्वसे श्रीचित्लक्ष्मीपत्नो अहोरात्र्यवास्य नक्षत्रानुपम् अस्मिन्नाव्यात्मन् इष्टं मणिशानाम् अमुषं मणिशानां सर्वं मणिशानां ओम शांति शांति शांति। शीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्चव्ययं उतां कृत्वा शेषानां यदन्नेनातिरोहति एतावानस्य महिमा अतो जाय विश्वपुरुषः पादोऽस्य विश्वभूतानि त्रिपादास्यां दिवि त्रिपादूत्वा उदयपुरुषः पादोऽस्याः भवात् पुनः ततो विश्वसक्रामा शासनेनाशने अभि तस्मात् विराडजायत विराजो आदिपुरुषः अजातो अत्यरिष्यत पञ्चाग्निमदो पुरः यत्पुरुषेण हविषा आदेव यज्ञमतन्वता असन्तो आस्यास्विताज्ञान् ग्रीष्मविघ्नस्तरद्दविः सप्ताशां हृदयः सप्ता समिधः कृताः देवा यज्ञं तन्वनाम् अपप्नात् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षां पुरुषं जातमत्तः तेन देवा आयजन्ता साध्या कुशयश्चये तस्मात् स्वा अजायतः सामानि विद्यते चन्दागुंसि विद्यते तस्मात् शाता अजावयः
यत्पुरुषं पतितसोऽकदीतामुकल्पया मुखं कीमास्य गौबाहुं बाहुरो पादामुच्यते ब्राह्मण्योऽस्य मुखमासीत् बाहु राजन्यस्तुतः गुरु प्रदेशे इत्येषे पद्माहुं सूत्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्य अजायत मुखादिन्द्रस्याख्यस्य प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं श्रीकृष्णोदरसमर्थम् पद्मा भूमि विश्वस्तोत्रां सदा लोकागं सकल्पया वेदाहमेनं पुरुषं महन्तं धारित्वर्णं मनस्वारे सर्वाणि रूपाणि विचित्य तीरा नामान्तान् विदां विदास्ते दाता भुरिस्त्यादमुदाजहारा शिक्रहा प्रतिज्ञानवदसस्तः तमेव विद्यां देवाः तान् धर्मान् प्रथमान्यासान् देहानाकं महिमानसन्ते चक्रपूर्वे साध्यासन्ति देवाः आद्यः सम्भूतः गुरुवेरसाच्चां विश्वकर्मणा समवर्ततादि तस्य तिष्ठा तत्पुरुषस्य विश्वमाजानमाग्रे वेदाहमेनं पुरुषं महन्तं धारित्वर्णं गन्धस्वारे सर्वाणि रूपाणि विचित्रीरा नामानि स्वां भूतां यदास्ते दाता पुरुष्यादमुदाजहारा शक्यः प्रतिज्ञानबलिदस्तत्रः तमेव विद्यानां वर्तभवति नान्यः बन्ध आयुधायुक्ते यज्ञेन यज्ञमयं देवाहुतानि धर्माणि प्रथमान्यासां देहानाकं मृत्युमानन्ते तत्रपूर्वे साध्यासन्ति देवाः क्षेमाय पुनरागमनाय च आद्यः सम्भूतः भृगुवेदसाच्च विश्वकर्मणा समवर्त्वादि तस्य दृष्टा विधिद्रोम्यति तत्पुरुषस्य विश्वमाशानमाग्रे वेदाहमेकं पुरुषं महन्तं आदित्यवर्णं पुरुषपरात् तमे विद्यानां प्रभवति नान्यः बन्ध आयनायुक्ते यज्ञेन यज्ञमयं देवाः तानि प्रथमान्यासां देहानाकं महिमानन्ते तत्रपूर्वे साध्यासन्ति देवाः आद्यः सम्भूतः पृथ्वीरसाच्च विश्वकर्मणा संवर्ततादि तस्य दृष्टा विद्रोप्यते तत्पुरुषस्य विश्वमाशानमाग्रे वेदशासनेनाक्षरे अपि तस्मात् विराडशाहिता विराजो आदिपुरुषः स जातो अत्यरिष्यता पञ्चाभिमदप्रहं यत्पुरुषेणाभिषा देवा यज्ञमन्मता सन्तो आसासिदाज्यां ग्रीष्मैत्मस्रद्धविः सप्ताशानुर्यः सप्ता समिधः कृताः देवा यज्ञं तन्मनां हपप्नान् पुरुषं पशुं तं यज्ञं बर्हिषे प्रोक्षान् पुरुषं जातमक्तः तेन देवा आयन्ता साध्या विशेष्ये तस्मादस्वादयः संवृतं विषादाज्यां पशुगान्तिदेवः यज्ञान् परण्यान् विधामस्ये तस्मादस्सासमृतः च सामानुज्ये चन्दांसि गुज्रे तस्मात् जाता अचावयः यत्पुरुषं परिदहो कदीतामुकल्पया कुकुङ्गीमास्तावाहो कावोरो बाधावच्ते ब्राह्मण्याः सुमुखमासीत् बाहो राजनियुक्तः गोरो तदेशे द्वेषे पद्मागुं सूत्रो अचायिता चन्द्रमा मनसो जातः आद्यः सम्भूतः पृथुवेदसाः च विश्वकर्मणा संवर्ततादि तस्य द्रष्टा विदुद्रोमेति तत्पुरुषस्य विश्वमाशानमाग्रे वेदाहमेनं पुरुषं महन्तं आदित्वर्णं भुवस्पारे सर्वाणि रूपाणि चिराः नामानि भूतां यदास्ते दाता पुरुषस्यादुराजः शक्तः प्रविद्यान् धृतस्तः तमेव मिथ्यानां प्रबोधि नान्यः वन्दादित्यापेनाय प्रजापति चन्द्रव्यन्तः आशायमानं संगमामाय सुखमाय आपो जनयदा जनः हनुमत् लक्ष्मण समेत श्री सीतारामचंद्र स्वामिने नमः। ओम चिन्नोरा वणिमहे गातुं विज्ञाया गातुं विज्ञपते दैवी स्वस्तिरस्तनः स्वस्ति मानसेभ्यः ऊर्ध्वं जिगातिवेश्यं चिन्नामस्तित्यपदेशं संस्पदे ओम शान्ति शान्ति शान्तिः। सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् तपोभिः विश्वतो रुक्त्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यक्षपव्यं उतां तत्त्वा शेषानां यदन्नेनातिरोहति एतावानस्य महिमा अतो जाया विश्वपुरुषः पादोऽस्य विश्वभूतानि पादास्यां पृथिवी पादमुक्त्वा उदे पुरुषः पादोऽस्याः भवात् पुनः ततो विश्वस्य
शेषनेनाशने अभि तस्मात् विराडजायत विराजो आदिपुरुषः स जातो अत्यरिष्यता पञ्चाभिमदपुरः पुरुषेण अंशा देवा यज्ञमतर्वता संतो सीतारामचंद्र स्वामिने नमः।